దక్షిణామూర్తి స్తోత్రం చేసేవాణ్ణి శనిశ్వర గ్రహం కూడా చనకపోతే కారణం ఏమిటంటే బలహీనంగా ఉన్న గురుగ్రహాన్ని అది బలవంతం చేస్తుంది జాతకం అంత గొప్ప స్తోత్రం ఈ ప్రపంచంలో వాంగ్మయం మొత్తం మీద ఉన్న ఒకే ఒక్క స్తోత్రం దక్షిణామూర్తి స్తోత్రం ఇంకొకటి లేదు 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 తత్తుల్యము కాదు అదొక్కటే అంత శక్తివంతం అందుకే శంకరాచార్యుల వారి అంతా ఒకే Să amână la clăsă, vințină Dacșinamurti, stotram, ocate, ocate. Mounam biafchea pragradita paradrâmba tatvam iuvânam Vârșiștan teva santruși ganei Aulutam brambanistai Ačari karakalita स्वात्मा रामं मुदितवगनं दक्षिणामूर्तिमीरे फोटविटपि समीपे भूमिभागे निषण्डम् सकलमुनिजनानां ज्ञानदातार मारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमर्ण दक्षुं नमामि चैत्रं वपतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानम् शिष्यास्तु छिन्नसंशयाः मिधये सर्वविद्यानाम् भिषे भवरोगिणा गुरने सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणपाथाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः जिद्घनाय महेशाय वटमूढनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः ईश्वरो गुरुराग्ति मूर्तिभेदविभागिने व्योमवर्व्याप्तदेहाय दक्षिणामूर्तये नमः अङ्गुष्ठधर्जनी योगमुद्राव्याजेन योगिनां श्रुत्यर्धं ब्रह्मजीवैक्यं दर्शयं योगता शिवः विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निय यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमे तस्मै श्रीगुरुमूर्तये न म श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो च गदितं प्राङ्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विधृं महायोगी वै स्वेच्छया तस्मै श्रीगुरुमूर्तये न मयितम् श्रीदक्षिणामूर्तये यस्यैव स्फुरणम् सदात्मकमसकल्पार्धकम् भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रिताम् यस्साक्षात्करणृत्तिर्भवान् भो निधौ तस्मै श्रीगुरुमूर्तये नमयितं श्रीदक्षिणामूर्तये नानाचित्रघटोदरस्थितमः दीपप्रभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणाद्वारा बहिःस्पन्दते जानामि तमेव भान्तमनुभाते तत् समस्तं जगे तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये देहं च लाम् बुद्धिं च शून्यं विदुः स्त्री बालान्धजडोपमास्त्वहमिति भ्रान्ता प्रसम्पादिनः मायाशक्तिविलासकल्पितमः व्यामोह तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये माया समाच्छादनात् सन्मात्रा करणोपसंहरणतो योऽभूत् सुप्ता पुमान् रागस्वाप्समिति प्रबोधसमये यत्प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदा निषुतदा सर्वा स्ववस्थास्वपि व्यावृत्तास्वनुवर्तमानमामित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति पचतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये न इदम् श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राप्यात्मना भेदतः स्वप्ने जागृतिवाय एष पुरुषो माय परिभ्रामितः तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये भूरम्भांस्य नलो निलोम्बरमहर्नातोहि मांशु पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्च विद्यते विमृशतां यस्मात् परस्माद् विभो तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं स्तवे

కొన్ని కోట్ల జన్మలు తపస్సు చేస్తే వచ్చేటటువంటి జ్ఞానం ఆ శ్లోకాలు రోజు చదువుకోవడం వల్ల వస్తుంది నే చెప్పట్లేదు శంకరుడు చెప్పేశారు ఆఖరి శ్లోకంలో ఈ శ్లోకాల్ని ఈ స్తో దక్షిణామూర్తి స్తోత్రాన్ని ప్రతిరోజు ఎవరైతే చదువుకుంటున్నారో చదవడం చేత కాని వాళ్ళు చదువుకోవడం వచ్చిన వాళ్ళు చదివితే వింటున్నారో విని ధ్యానం చేయగలుగుతున్నారో ధ్యానం చెయ్యలేకపోతే కనీసం పఠిస్తున్నారో వింటున్నారో ఇలాంటి వాళ్ళందరికీ కూడా సర్వాత్మత్వమితి స్ఫుటీకృతమిదం ఆత్మ అనుభవంలోకి రావడమే కాదు దానితో పాటుగా సమస్త సిద్ధులు కూడా కలుగుతాయి